ദശകം 53 ധേനുകാസുരവധം. अतीत्य बाल्यं जगदां पदे त्वम् उपेत्य पौगन्धवयो मनोज्ञम् उपेक्ष्य वत्सा वनमुत्सवेन प्रावर्तदा गोकणपालनायाम् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव तीर्णः तदेव देवारभधास्तदा यत् कदापि रामेण समं वनान्दे वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसख्यस्य वाचा मोदादगादेनुककाननं त्वम् उत्तालदालीनिवके त्वद्युक्त्वा बलेन दूतेद बलेन दोर्भ्यां मृदुःखरश्चाभ्यपतत्पुरस्तात् फलोत्करोदेनुगदानवोऽपि समुद्यतो दे दैनुकपालनेऽहं कथं वदं दैनुकमद्य पूर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौकयोधारमजीखनस्त्वं तदीयभृत्यानविजम्बुगत्वे नोपागदानग्रजः संयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु केलन् भगवन्निरास्तः विनिघ्नदि त्वय्यद जम्बुकौखं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येदि सुरैर्नुतस्त्वं सत्यं फलं जातमिहेदिहासी बालैः समं तालफलान्यभुङ्क्ताः मद्दुद्रवसृन्धि बृहन्ति तानि फलानि मेदो भरबृन्धि भुक्त्वा तृप्तैश्च तृप्तैर्भवनं फलौकं फलद्भिरामा खलु बालकैस्त्वं हदो हदो धेनुक इत्युपे फलान्यदभिर्मधुराणि लोकैः जयेदि जीवेदि नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।